इंद्रप्रस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरी शनैश्चरः मन्दः पिप्लादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरः कृता पीडा न कदाचित् भविष्यति। नमस्ते गौडसंस्थाय पिङ्गलाय नमोऽस्तुते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तुते नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंगाय नमस्ते सौरये विभो नमस्ते मन्दसंगाय शनैश्चर नमोऽस्तुते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च।